वैदिक सम्मेलने सर्वेषां कृते स्वागतं सुस्वागतं च व्याहरामि। मम विषयः वैदिक इन्द्रतत्त्वस्य भागवतीय स्वरूप द्वन्द विमर्शः। अहम् इदानीं वेदे इन्द्रतत्त्वं कीदृशम् अस्ति तद् सामान्यतया पच्मि। वेदे इन्द्रस्य स्वरूपं रहस्यात्मकम् अस्ति, पुनश्च इन्द्रशब्दस्य व्याख्यायां कोशे यत् वर्तते इति परमेश्वरीये तस्मात् राप्रतये इन्द्रशब्दः निष्पद्यते। तस्यार्थ भवति परमैश्वर्यशाली देवानाम् अधिपति पूर्वादिधिपति अदितिपुत्र सचिपति देवराजः इन्द्र। तस्य वाहनम् ऐरावत पुरी अमरावती वनं नन्दनं पुत्रः जयन्त ऋषभ मृगांश्च अस्त्रं वज्रम् इति कोशादिषु इन्द्रस्य सामान्य परिचय प्राप्यते। तर्हि वेदानुसारम् इन्द्रस्य व्युत्पत्ति अतीव दुर्बध्या। शतपथ ब्राह्मणे इन्द्र धातो इन्द्र शब्दस्य उत्पत्ति निहिता तस्यार्थ प्रकाशक एव निरुक्तकारेण यास्केन इन्द्र शब्दस्य नानाविध उत्पत्ति कृता। इन्द्रेण साकं वृषभ शब्दस्य सम्बन्धत्वादयं शारीरिक शक्तेः द्योतक इति निरुक्तकारः प्रस्तौति। यास्काचार्येण निरुक्ते इन्द्रसप्तस्य व्युत्पत्तयः इत्थम् उल्लिखितम्। इन्द्रस्य पौराणिकं स्वरूपं वेदेषु प्रतिपादितानां मन्त्राणां पोषणं पुराणैरेव ज्ञायते। वेदे सूक्ष्मरूपेण अथवा रहस्यात्मकरूपेण इन्द्रस्य कृते ये मन्त्राः निर्दिष्टाः सन्ति तेषां विस्तृता व्याख्या व्यासदेवेन श्रीमद्भागवतादिषु पुराणेषु कृता अस्ति। तर्हि वेदेषु येषां तत्त्वानां येषां विषयाणां वर्णनं मन्त्ररूपेण वर्तते श्रीमद्भागवतादिषु पुराणेषु ते विषयाः आकर्षक बुद्धिगम्य मनोग्राह्योपदेशप्रद कथानकरूपेण वर्णनं कृतं भगवता व्यासदेवेन। अतः श्रीमद्भागवतादीनां महापुराणानाम् अध्ययनेन वेदार्थनिधीनाम् उपलब्धि भवितुम् अर्हति इति नास्ति सन्देह लेस। वेदेषु प्रतिपादितानां मन्त्राणां पोषणं भागवते एव प्राप्तुं शक्यते। वैदिकमूलमन्त्रस्य सन्दिग्धार्थः भागवते स्पष्टतया अवबुध्यते। तर्हि अत्र भागवते इन्द्रस्य कीदृशं स्वरूपं तदेव वच्मि। भागवते इन्द्रस्य स्वरूपं प्रथमतया भवति स भवति द्वादशादित्येषु प्रथमः। ऋग्वेदस्य अनेकेषु मन्त्रेषु द्विस्थानीयदेवानां मध्ये आदित्यगणः स्वतन्त्रस्थानं भजते। पुराणसाहित्ये अन्यत्र तात्कालिकसाहित्ये आदित्यगण उत्कृष्टदेवतारूपेण परिगणितः। व्यासरस्तेषु प्रायः सर्वेषु पुराणेषु इन्द्रः आदित्येषु अन्तर्भूतेति मतं विलोक्यते। भागवतानुसारेण कश्यप प्रजापति सकाशात् अदितेः द्वादश पुत्राः जाताः, ये खलु आदित्या इति उच्यन्ते। अदिति इति शब्दात् अपत्यार्थगण्या प्रत्ययकृते दितिदित्यपत्युत्तर पदानीय इति पाणिनीयसूत्रानुसारम् आदित्यशब्द निष्पद्यते। इन्द्रः एतेषु आदित्येषु प्रथम इति भागवते तथा च हरिवंशे प्राप्यते। द्वितीयतः भागवते तस्य पर्जन्यदेवस्य स्वरूपं प्राप्तुं शक्यते। इन्द्रशब्द ऐश्वर्यशालिनः देवानां राज्ञः वाचकः। अयं हि देवः वेद इतिहास पुराणेषु बहुधा चर्चितः। अयं वृष्ट्यः देव इति उभयत्र वर्णितः। तर्हि एतस्मादेव प्रेरितः मेघा जलं भूमौ पातयन्ति। विविधै मे मुनिगन्धर्वादिभिः पूज्यमानोऽयं सर्वदा ऐश्वर्यशालित्वेन राराजते। अस्य धर्मपत्नी पुलोममुनेः तनया सचेति ज्ञायते। तस्य वाहनम् ऐरावतम् इति श्रीमद्भागवते लिखितं वर्तते। बहुभिः श्लोकैः तत्र भागवते तस्य सुखमय जीवनस्य चित्रं प्राप्तुं शक्यते। तस्येषेणोपजीवन्ति त्रिवर्ग फलहेतवे इति भागवतीय श्लोकात् स एव अस्य जगतः रक्षकः इत्यत्र नास्ति संशयलेश। एवं रीत्या सर्वजगत पूजितः सचिपति गुणैश्वर्यशालिपरिदेवाव देवेन्द्रस्य एवं रूपेण स्वरूपं भागवते प्रतिपादितं। भागवते मङ्गलाचरणेव इन्द्रस्य स्वरूपं स्पष्टतया प्रकटितं। भागवतीय मङ्गलाचरणे
तत्र लक्षणत्रयं दृश्यते, तानि लक्षणानि यथा गायत्र्या समारम्भ रुद्रासुर प्रसंग हयग्रीव ब्रह्म विद्यावृतम् इति लक्षण त्रीणि लक्षणानि सन्ति। तर्हि प्रथमतया भवती गायत्रीम् अधिकृत्य वन्यते धर्मविस्तरः पुत्रासुरवधोपेतं तद्भागवतं मिष्यते। श्रीमद्भागवते मङ्गलाचरणे धीम इति पदस्य व्याख्यायां विद्वंसः गायत्र्या च समारम्भो गायत्र्या भाष्य रूपोऽसौ तथा च जत्राधिकृत्य गायत्री इत्यादि भी प्रसिद्ध वचनै अर्थतः तथा च शब्दतः उभयविधा गायत्रीमेव प्रतिपादयन्ति। अनन्तरम् अपरं यदि अत्र विश्लेषणं क्रियते तर्हि अनयोः भागवतीय लक्षणयोः ज्ञायते यत् उभयौ लक्षणौ इन्द्र गोविन्द परकौ इन्द्र नारायण समन्वितौ च हयग्रीव ब्रह्म विद्योपदेशः तथा च पुत्रासुर पदवृतम् उभौ श्रीमद् भागवतस्य षष्ठ स्कन्धे एव सन्निहितौ। उभयत्र इन्द्र नारायणयोः लीला वर्णिता। हयग्रीव ब्रह्म विद्योपदेश प्रसंगानुसारं तत्र इन्द्रस्य पुत्रासुर वध प्रसङ्ग तत्र चर्चितः। तस्मिन् प्रसङ्गे दधीचेः स्वयशिरेण यथा ब्रह्म विद्योपदेशः दत्तः तदपि तत्र वर्णितः। तर्हि अहं तत् अधिकं न वच्मि, केवलम् अत्र श्रीमद्भागवतस्य हयग्रीव ब्रह्म विद्योपदेशे इन्द्रस्य लीला वर्णयामि। यदि अनयोः भागवतीय लक्षणयोः अनुशीलनं क्रियते यथा हयग्रीव ब्रह्म विद्योपदेशः पुत्रासुर बधपृत्तम् उभयत्र इन्द्र गोविन्दयोः तत्र माहात्म्यं प्रकटितम्। हयग्रीव ब्रह्म विद्योपदेशे कदाचित् इन्द्र विद्याधरप्सरभिः किन्नरैश्च स्तूयमानो परिलम्ब्य सः उच्चासने विराजमान आसीत्। तस्मिन्नेव काले अत्र सम्पूर्णं कथानकम् अत्र वर्णितं, समयाभावात् अहं न वर्णयामि। पुत्रासुर वध प्रसङ्गे अपि विश्वरूप सकाशात् इन्द्रस्य स्वर्ग विजय प्राप्ति चर्चिता। अग्रे भागवते तेनैव इन्द्रेण विश्वरूपस्य वधभृतं वर्णितं। महेन्द्रेण पुत्रस्य वधभृतं ज्ञात्वा हतपुत्र त्वष्टा इन्द्रस्य शत्रुः उत्पत्ति निमित्तं यज्ञं चकार। यज्ञात् भयंकर कालरूपं पुत्रासुरं ससर्ज पुत्रासुरेण पीडिता देवा नारायणं शरणं जगु। देवेभ्य दर्शनं दत्त्वा श्रीहरि दधीचे अस्थिभिः निर्मितेन वज्रेण पुत्रासुरं घातयितुम् उपदेश। इन्द्र तथैव चकार पुनश्च पुत्रासुरं घातयित्वा स्वर्गं पुनः प्राप्तवान्। इदानीम् अहम् उपसंहरामि। इत्थं भागवते सर्वत्र इन्द्रस्य वर्चस्वं स्थापितं वर्तते। भागवते दशमस्कन्धे गोवर्धन धारण प्रसङ्गे इन्द्र गर्भनाशोऽपि भगवता श्रीकृष्णेन कृतं वर्तते। तथापि वेदादारभ्य पुराणेषु सर्वत्र नारायणेन साकम् इन्द्रस्य माहात्म्यं प्रवर्णितं वर्तते। यद्यपि पुराणेषु इन्द्रस्य माहात्म्यं वेदेभ्य नूनम् अस्ति, तथापि देवकार्य साधने प्रयत्नशीलस्य इन्द्रस्य ऐश्वर्यं भागवतादिषु पुराणेषु सुस्वीकृतं वर्तते। मुख्यतः पर्जन्य देवरूपेण इन्द्रस्य माहात्म्यं भागवते बहु प्रगीतम् अस्ति। यथा परण्य भगवान् इन्द्रो मेघस्तस्यात्ममूर्तयः ते अपि वर्षन्ति भूतानां प्रीणनं जीवनं पयः। इत्थम् अहम् उपसंहरामि। इदानीं सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इति सर्वेषाम् उपस्थितानां विदुषीनां च पुनः एकवारं स्वागतं हार्दिकं कार्तज्ञं च विनिवेद्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्।